नमः श्रीयतिराजाय विवेकानन्दसूरये सच्चित्सुखस्वरूपाय स्वामिने तापहारिणे स्वामिने तापहारिणे। यथाग्ने दाहिका शक्ति रामकृष्णे स्थिता ह्य सर्वविद्या स्वरूपान्तां शारदां प्रणमाम्यहम्। ओं नमो ब्रह्मादिभ्यो ब्रह्म विद्या संप्रदाय कर्तृभ्यो वंश ऋषिभ्यो नमो महद्भ्यो गुरुभ्यः। सर्वोपप्लवरहित प्रज्ञानन प्रत्यगर्थो ब्रह्मैवाहमस्मि। श्रुति स्मृति पुराणानामालयं करुणालयं नमामि भगवत्पाद शंकरं लोकशंकरम्। ओम पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते। ओम शांति शांति शांतिः। दैवादित्वात् दैवात् वित्तात् व्युत्थानमेव नास्ति इति केचित्। यस्मात् बलेन हि किल व्युत्थानमिति तद्बलेन हि केचन मोक्षो नाम कः इति इदानीं जिज्ञासा भवति चेत् बहवः बहुप्रकारेण वदन्ति खलु। उपासनया मोक्षः इति, ज्ञानेन मोक्षः इति, कर्मणैव मोक्षः इति अनेके पक्षाः सन्ति। ते ये उपासनया मोक्षः भवति इति वदन्ति तत्पक्षावलम्बिनः वदेयुः किमिति दैवाद् वित्ताद् व्युत्थानं न सम्भवति, दैवाद् वित्ताद् व्युत्थानं नास्ति। कुतः? दैवं वित्तं हिरण्यगर्भ, दैवाद् वित्ताद् व्युत्थानं नास्ति इति केचित्। यस्मात् तद्बलेन हि किल व्युत्थानमिति एतावान् वै कामा इति पठितत्वात् एषणा मध्ये दैवस्य वित्तस्य हिरण्यगर्भाद् देवताविषयैव विद्या वित्तमित्युच्यते। तत्र एतावान् वै कामा इति पठित्वा वित्या विभागः कृतः कस्मात् व्युत्थानं कर्तव्यम् इति। इदं हिरण्यगर्भपर्यन्तं यद् उपासनं वर्तते तदपि उक्त्वा व्युत्थानम् उच्यते इति कृत्वा एतावान् वै कामा इति पठितत्वात् घटना मध्ये दैवस्य वित्तस्य हिरण्यगर्भादि देवताविषयैव विद्या वित्तमित्युच्यते देवलोकहेतुत्वात्। न हि निरुपाधिक प्रज्ञानघनविषया ब्रह्मविद्या देवलोकप्राप्तिहेतुः। दैवाद् वित्ताद् किं लभ्यते इत्युक्तौ देवलोकप्राप्तिः लभ्यते। परब्रह्मज्ञानेन निर्गुण निरुपाधिक प्रज्ञानघन परब्रह्मज्ञानेन देवलोकप्राप्तिस्तु न भवति खलु, मोक्षप्राप्तिस्तु खलु भवति इति कृत्वा उपासना अपि कर्मान्तर्गता संसारान्तर्गतैव। तस्मात् तत्सर्वमभवत् आत्मा ह्येषां न भवति इति श्रुतेः। तद्वदेन हि व्युत्थानं नाम आत्मज्ञानादि तत्र संन्यासः विद्वत् संन्यासः आश्रम संन्यासः इति प्रधानतयो द्विधः। अतः विद्वत् संन्यासे उच्यते। विद्वत् संन्यासे किं भवति इत्युक्तौ यदा अयम् आत्मज्ञानवान् भवति, आत्मज्ञानवान् भवति इत्यस्य कः अर्थः? नाहं मनुष्यः अपि तु अहं परं ब्रह्मैव इति ज्ञानमस्ति चेत् तस्मिन् एतावत्पर्यन्तं गौरवः
अहं तादृशः अहम् अमुकः इति ज्ञानानि सर्वाण्यपि नश्यन्ति खलु नश्यन्ति वा न वा आम् आम् अहं परिच्छिन्न एतावत्पर्यन्तं संसारदशायां यानि यानि ज्ञानानि आसन् तानि सर्वाण्यपि ज्ञानानि नश्येयुर्वा न वा अहं ब्रह्मास्मि इति ज्ञानात् इदमेव व्युत्थानं विद्वत्सन्न्यासः नाम अयमेव इतः परं सः किमपि न करोति कुतः कामना अस्ति चेत् मम स्वर्गे अभिलाषा वर्तते चेत् यागं करोमि क्रिकेट् मैच मध्ये मम रुचिरस्ति चेत् पश्यामि वृद्धाः सन्ति पश्यन्तु यत्र क्रिकेट् मैच मध्ये तेषाम् इच्छा न भवति ते न पश्यन्ति दर्शने इच्छा खलु हेतुः तद्वदेव यदा अहं ब्रह्मास्मि इति साक्षात्कारो जातः क्रिकेट् मैच इत्येव अत्यन्तं समीचीनम् उदाहरणं कुतः IPL पश्यन्ति वा वर्ल्ड कप पश्यन्ति भवन्तः छात्राः इति कृत्वा फाइनल मध्ये भारतदेशस्य पराजयो जातः पराजयं परन्तु ते पराजय प्रयुक्त दुःखं ते अनुभवन्ति ये क्रीडन्ति ते अनुभवन्ति किन्तु पराजय प्रयुक्तं यत् दुःखं इतरेषामपि अस्ति यः पश्यति तस्य इतोपि दुःखं भवति अरे हार गए हैं बहु दुःखं भवति पिता भवति पुत्रस्तु रोदिति मैच हार गए पितुः तत्र कोऽपि किमपि दुःखं नास्ति एतस्मिन्नेव विषये एकस्य दुःखं वर्तते अपरस्य दुःखं नास्ति पराजयस्तु उभयोः समः एकस्य दुःखं किमर्थमस्ति एकस्य दुःखं किमर्थं नास्ति इत्युक्तौ तस्य क्रिकेट् मैच इत्यस्य उपरि एकस्य अभिमानं नास्ति अभिमानो नास्ति एकस्य तु अभिमानो सः क्रीडति कोहली इति जनः एकः क्रीडति इति न चिन्तयति अहमेव इति चिन्तयति इति कृत्वा तस्य यावत् दुःखं तदपेक्षया अस्य अधिकं दुःखं भविष्यति यः नाभिमन्यते तस्य हार गया जिसमें क्या बात है यस्य अभिमानो नास्ति सः किं वदति तस्य दुःखमेव नास्ति अर्थात् यः वस्तुतः दुःखम् अनुभवति तस्य स्वाभाविकं दुःखं नास्ति इति अवगतं खलु यदि स्वाभाविकं दुःखं चेत् भारतदेशे यावन्तः प्राणिनः सन्ति तेषां सर्वेषां दुःखं भवेत् तथा दुःखं नास्ति इति कृत्वा अन्यदीयं दुःखम् आत्मनि आरोप्य अयम् अहोहो यो इति वदति वस्तुतः तत्र यदा अभिमानो नश्यति तदा सर्वं स्वस्थमेव भविष्यति इदमेव व्युत्थानं नाम उठ के जाना ऐसा नहीं है हिंदी जानते हैं हिंदी समझते हैं हाँ गुरुजी दैवाद् वित्ताद् विदां भवति एतं वैतमात्मानं विदित्वा इति विशेषवचनात् तस्मात् त्रिभ्योऽप्येतेभ्यः अनात्मलोकप्राप्तिसाधनेभ्यः एषणाविषयेभ्यो व्युत्थाय इत्येव अर्थः एष दैवाद् वित्ताद् नास्ति इति न वक्तव्यं सामान्यतः यद् एषण वित्तत्रयं प्रतिपादितं तस्माद् वित्तत्रयादपि व्युत्थानं श्रुते सम्मतं वर्तते तस्मात् त्रिभ्योऽप्येतेभ्यो अनात्मलोक प्राप्तिसाधनेभ्यः एषणाविषयेभ्यो व्युत्थाय एषणा नाम कः कामः एतावान् वै कामः इति श्रुतेः एतस्मिन् त्रिविधे अनात्मलोक प्राप्ति साधने तृष्णाम् अकृत्वा इत्यर्थः व्युत्थाय इत्यनाम इदानीम् इदमेव मया उक्तं यस्य क्रिकेट् मैच पितुः क्रिकेट् मैच इत्यस्य उपरि तृष्णा नास्ति चेत् तस्य दुःखं नास्ति मम तु दुःखं वर्तते तृष्णा वर्तते अय्यय्यो वस्तुतः मम तेन सह कश्चन सम्बन्धो वर्तते वा क्रीडन्ति 11 जनाः एनं पराजितवन्तः अपरे 11 जनाः
तस्मात् परंपरा संबंधोऽपि मम नास्ति, अहं केवलं द्रष्टा अस्मि, तथापि मम दुःखमस्ति। कुतः मम अयं देशः, मम इदं जेट् इति किमुच्यते, टीम् इति अस्ति इत्युक्त्वा खलु ममत्वं तत्र प्रतिबन्धकमासीत्। यस्य तस्मिन्नेव विषये ममत्वं नास्ति तस्य तु दुःखं नास्ति, यस्य तु तस्मिन् टीम् मध्ये ममत्वं वर्तते तस्य तु दुःखमधिकं जातम्। सर्वा हि साधनेच्छा फलेच्छैव अतो व्याचष्टे। श्रुतिः एकैषणा इति। कथं? या एव पुत्रैषणा सा वित्तैषणा अदृष्टफल साधनतुल्यत्वात्। या वित्तैषणा कर्मभूता सा लोकैषणा फलार्थैव सा। सर्वः फलार्थ प्रयुक्त एव हि सर्वं साधनम् उपादत्ते। अतः एकैव श्रुतौ एवं वर्तते। ब्राह्मणाः पुत्रैषणायाश्च वित्तैषणायाश्च लोकैषणायाश्च व्यर्थाय अथभिक्षाचर्यं चरन्ति इति वर्तते। इत्युक्त्वा या ह्येव पुत्रैषणा सा वित्तैषणा, या वित्तैषणा सा लोकैषणा, ह्येते एषणे एव भवतः इत्युक्तम्। परन्तु यथाश्रुतव्याख्याने कश्चन क्लेशो वर्तते खलु। या ह्येव पुत्रैषणा सा वित्तैषणा, पुत्रैषणा वित्तैषणा एकं कथं भवति? न भवति खलु। श्रुतौ या ये पुत्रैषणा सा वित्तैषणा, या वित्तैषणा सा लोकैषणा इत्युक्तम्। इदं अभिप्रायः इत्युक्तौ भाष्यकाराः अत्र विवरणं कुर्वन्ति। कीदृशं विवरणं कुर्वन्ति पश्यन्तु। या एव अत्र या वित्तैषणा सा पुत्रैषणा, या वित्तैषणा इदम् अनयोः एषणात्रयमुक्तं तत् एषणात्रयस्यापि ऐक्यं प्रतिपाद्यते। ऐक्यं कथं सङ्गच्छते? पुत्रैषणा अन्या, वित्तैषणा अन्या, लोकैषणा अन्या इति आबालं जानाति खलु इति प्रश्ने समाधानं वदन्ति। अदृष्टं तु एषणा इत्यनेन दारपरिग्रहः इत्यर्थः उक्तः। पुत्रैषणा इत्यस्य अर्थः कः उक्तः? दारपरिग्रहः, विवाहकरणं, दारसङ्ग्रहः। विवाहकरणं लौकिकसुखार्थं वा न, अदृष्टार्थं। विवाहे सति धर्मसन्तानम् उत्पद्यते, धर्मसन्ततिद्वारा लोकस्य क्षेमः, यज्ञादि साधनानुष्ठान योग्यता सिद्धिः। एवमेव खलु विवाहस्य प्रयोजनम्। अतः इदम् एषणात्रयं यद्वर्तते अन्ततो गत्वा अदृष्टरूपमेव फलं जनयति इति कृत्वा तत्साम्यात् इदं तृतीयम् एषणात्रयम् एकम् इत्युक्तम्। अवगतं वा? आम्। अदृष्टफल साधनत्वतुल्यत्वा। या वित्तैषणा कर्मभूता सा लोकैषणा फलार्थैव सा। पश्यतु, वित्तैषणा नाम कर्म इत्युक्तम्, कर्मणि इच्छा इत्युक्तम्। कर्म किमर्थं कर्तव्यं? देवलोकादिप्राप्त्यर्थं, देवलोको वा स्वर्गो पितृलोको वा इत्यादि साधनार्थं। या हि साधनेच्छा सा फलैच्छेव इत्युक्तम्। अतः साधनेच्छा या भवति फलेच्छा प्रयुक्तैव साधनेच्छा भवति। फले एव भवति। साधने इच्छा साक्षात् फलं साधनं विना न सम्पादयितुं शक्यते इति कृत्वा साधने इच्छा भवति। वस्तुतः साधने इच्छा नाम का? फले इच्छा एव। या हि वित्तैषणा एव च श्रुतिः सम्यगेव उक्तवती। सर्वः फलार्थप्रयुक्त एव हि सर्वं साधनम् उपादत्ते। फलार्थप्रयुक्त एव हि सर्वः फलार्थप्रयुक्त एव हि सर्वं साधनम् उपादत्ते। अतः एकैव एषणा, लोकेषणा या
सा साधनमन्तरेण सम्पादयितुं न शक्यते इति साध्यसाधने यस्मात् एते एषणे एव भवतः तस्मात् ब्रह्मविदो नास्ति कर्म कर्म साधनं वा अत्र लोकैषणा वित्तैषणा इत्यादिना एकेन फले साध्यमुक्तम् एकं साधनमुक्तम् परन्तु यः ब्रह्मवित् ब्रह्म वेदितुमिच्छति तस्य देवलोकादिप्राप्त्यापि किञ्चित् प्रयोजनं नास्ति कर्मादिनापि किञ्चित् प्रयोजनं नास्ति ततः पूर्वं यद् कर्म द्वितीयं किम् इच्छा भार्य तदर्थं यः भार्यादिसङ्ग्रहः तेनापि प्रयोजनं नास्ति इति कृत्वा ते तत्र यद्यपि एकं साधनम् एकं साध्यम् अनेन ब्रह्म अनेन साध्येन अनेन साधनेन च ब्रह्मविदः उपयोगो नास्ति इति कृत्वा श्रुतिः किं वदति उभे ते ह्येते एषणे भवतः अन्ततो गत्वा लोके द्विविधैव एषणा भवति एका साधनेषणा अपरा साध्येषणा न कर्तव्या साध्येषणादपि व्युत्थानमपेक्षितं साधनेषणातः अपि व्युत्थानमपेक्षितम् इत्यर्थः ते एते एषणे भवतः साधनमन्त्रेण अन्तरेण सम्पादयितुं न शक्यते इति साध्यसाधने उभे हि यस्मादेते एषणे एव भवतः तस्मात् ब्रह्मविदः कर्मसाधनं वा नास्ति अतः ये अतिक्रान्ताः ब्राह्मणाः सर्वं कर्मसाधनं च सर्वं देवपितृमानुषनिमित्तं यज्ञोपवीतादि तेन हि दैवं पितृयं मानुषं च कर्म क्रियते निवेदं मनुष्याणामित्यादि श्रुतेः तस्मात् पूर्वे ब्राह्मणाः ब्रह्मविदो व्युत्थाय कर्मभ्यः कर्मसाधनेभ्यश्च यज्ञोपवीतादिभ्यः परमहंसपदि पारिव्राज्यं प्रतिपद्य भिक्षाचर्यं चरति सर्वं कर्म ये अतिक्रान्ताः ब्राह्मणाः सर्वं कर्मसाधनं च किं सर्वं दैवं मानुषं दैवं वित्तं पितृवित्तं मानुषं वित्तम् इति दैवं पितृयं मानुषम् इति कर्म भवति दैवं कर्म मानुषं कर्म पितृयं कर्म इदानीम् एते ब्राह्मणाः ये सन्ति दैवात् कर्मणः पित्र्यात् कर्मणः मानुषात् कर्मणः किमिदं यज्ञोपवीतादि तेन हि दैवं पितृयं मानुषम् एतेषां त्रयाणामपि एकं समानं वर्तते यज्ञोपवीतादि यज्ञोपवीतं नास्ति चेत् दैवं कर्म कर्तुं न शक्यते पितृयं कर्म कर्तुं न शक्यते मानुषं च कर्म कर्तुं अतः इदं सर्वं मिलित्वा ये अधिकं सर्वं ब्राह्मणाः सर्वं कर्मसाधनं तत्र सर्वं कर्मसाधनम् इत्युक्तौ सामान्यं कर्मसाधनम् इत्यर्थः देव इदं नास्ति चेत् सामान्यं यदा नास्ति विशेषः सुतरां नास्ति इति खलु आयाति द्रव्यत्वमेव नास्ति चेत् पृथिवी एकस्मिन् एकं द्रव्यम् एकं वस्तु स्वीकृत्य अत्र द्रव्यत्वमेव नास्ति इति पृष्टे उक्ते पृथिवीत्वमस्ति इति शङ्का भवति वा न भवति अतः सामान्यतः यज्ञोपवीतादि निराकरणे इदानीं तस्य कर्माधिकार एव नास्ति खलु तदेव चेत् चिन्तयन्ति देवपितृमानुषनिमित्तं यज्ञोपवीतादि तेन हि यज्ञोपवीतादि दैवपितृमानुषनिमित्तं यज्ञोपवीतादि तत्र काम तेन हि यज्ञोपवीतादिना दैवं पितृयं मानुषं च कर्म क्रियते विपरीतं मनुष्याणाम् इति कुतः यज्ञोपवीतं ब्रह्मयज्ञं कुर्वन्ति ब्रह्मयज्ञस्य अन्ते देव ऋषि पितृतर्पणानि भवन्ति तत्र देवतर्पणम् उपवीतं कर्तव्यं ऋषितर्पणं निवीतं कर्तव्यं पितृतर्पणं प्राचीनावीतं कर्तव्यम्
तर्पणमेव न कर्म निवेदं मनुष्याणां प्राचीनां वेदं पितॄणाम् उपवेदं मनुष्य इति श्रुतिः वदति ऋषिप्रयुक्तं पूजादिकं यदा क्रियते तदा निवीतं भवेत् निवीतं नाम न जाने सारवत् भवेत् एवम् उपवेदं नाम दक्षिणहस्तस्य उपवेदं दक्षिणहस्तस्य अधस्तात् भवेत् प्राचीनवेदं नाम वामहस्तस्य पृष्ठे भवेत् समझ रहे हो तस्मात् पूर्वे ब्राह्मणः ब्रह्मविदः व्युत्थाय कर्मभ्यः कर्मसाधनेभ्यः यज्ञोपवीतादिभ्यः इदानीं पूर्वे तेषां गतिः आलोचनीया तेषां स्थितिः आलोचनीया रामकृष्णपरमहंसादिभिः किम् आचरितम् इत्येव खलु वयं पश्यामः ते ब्रह्मविदः ते किम् अकुर्वन् तस्मात् पूर्वे ब्राह्मणाः ब्राह्मणा नाम ब्रह्मविदः युद्धाय तस्मात् युद्धाय कर्मभ्यः कर्मसाधनेभ्यश्च कर्मसाधनविवाहादिकं ततः युद्धाय साधनेभ्यः यज्ञोपवीतादिभ्यः परमहंसपरिव्राज्यं प्रतिपद्य भिक्षाचर्यं चरन्ति भिक्षार्थं चरणं भिक्षाचर्यं चरन्ति त्यक्त्वा स्मार्तं लिङ्गं केवलम् आश्रममात्र शरणानां जीवसाधनं पारिव्राज्य व्यञ्जकम् इदानीं वदन्ति तर्हि संन्यासाश्रमं स्वीकुर्वन्ति चेत् दण्डादिकं स्वीकुर्वन्ति भवन्तः एकं त्यक्त्वा अपरं गृहीतवन्तः संन्यासाश्रमो नाम श्वेतवस्त्राणि त्यक्तवन्तः कषायवस्त्राणि स्वीकृतवन्तः पुनः दण्डः कमण्डलुः शिष्याः एते सर्वे पुनः केवलं घर बदले केवलं भवद्भिः गृहपरिवर्तनमेव कृतं किं व्युत्थानं नाम त्यागः खलु अत्र त्यागः कः अस्ति इति शङ्का भवति तदा भिक्षाचर्यं चरन्ति त्यक्त्वा स्मार्तं लिङ्गं स्मृत्या ब्राह्मणस्य कृते यानि लिङ्गानि उक्तानि तानि यज्ञोपवीतादीनि तानि त्यक्त्वा आश्रमात्रशरणानाम् आश्रमात्रं स्वीकृत्य जीवनसाधनं पारिव्राज्यव्यञ्जकम् अयं संन्यासाश्रमे वर्तते इति स्वयम् अनुभवितुं न परः यः अस्ति अन्यः सः चिन्तयति अयं संन्यासाश्रमे वर्तते अस्य आदरः मया कर्तव्यः तस्य आदरः मया कर्तव्यः इत्यभिप्रायेण भिक्षाचर्यं चरन्ति त्यक्त्वा स्मार्तं लिङ्गं केवलम् आश्रममात्रशरणानां जीवनसाधनं पारिव्राज्यव्यञ्जकम् विद्वान् लिङ्गवर्जितः लिङ्गो ब्रह्मज्ञो अव्यक्तलिङ्गः अव्यक्ताचारः इति स्मृतम् अथ परिव्राट् वर्णवासः परिव्राट् विवर्णवासाः मण्डलो अपरिग्रहः इत्यादि श्रुतेः सशिखां केशां निःसृत्य विसृज्य यज्ञोपवीतमिति च अत्र इदानीं विचारः समीचीनः विचारः इदानीं व्युत्थाय अथ भिक्षाचर्यं चरन्ति इत्यस्मिन् वाक्ये भाष्यकारैः कथं व्याख्यातम् अत्र पारिव्राज्यं विधीयते अनेन सन्न्यासाश्रमेऽपि चतुर्विध सन्न्यासाश्रमो वर्तते अत्र परमहंसपरिव्राजक सन्न्यासाश्रमः इति अन्तिमः उत्कृष्टः सन्न्यासाश्रमः सः अत्र अनया श्रुत्या उच्यते भिक्षाचर्यम् अत्र परमहंसपारिव्राज्यसन्न्यासः त्रिदण्डेनैव यतिश्चैव तत्र मया उक्तं खलु तत्र प्रथमविध सन्न्यासे द्वितीयविध सन्न्यासे यज्ञोपवीतादि त्यागो नास्ति कुटीचक सन्न्यासः इत्यादि सन्न्यासादिकं भवति तत्र यज्ञोपवीतादि त्यागो नास्ति अवगतं वा तत्र सन्न्यासाश्रमे भवन्ति परन्तु यज्ञोपवीत शिखादीनां निराकरणं नास्ति
परन्तु अत्र भाष्यकाराः भिक्षाचर्यं चरन्ति इत्यस्य व्याख्यानस्य कथम् इति पङ्क्तेः कथं व्याख्यानं कृतवन्तः यज्ञोपवीतादिकं त्यजन्ति इति व्याख्यानं कुर्वन्ति तेन किं ज्ञायते इदं तु परमहंसपारिव्राज्यकसन्न्यासे एव तदत्र प्रतिपाद्यते इदं यद् सन्न्यासाश्रमः वर्तते सन्न्यासाश्रमेऽपि आश्रमधर्मप्रयुक्ताः धर्माः केचन भवन्ति आश्रम इदानीं ब्रह्मचारी भवति चेत् ब्रह्मचार्याश्रमे केचन धर्माः तेषामनुष्ठानेन किञ्चित् पुण्यम् एवं सन्न्यासाश्रमेऽपि केचन कानिचन अनुष्ठानानि भवन्ति तेषामनुष्ठानेन ब्रह्मलोकप्राप्तिः एव भवति न तु ब्रह्मज्ञानं भवति अवगतं वा ब्रह्मलोकप्राप्तिस्तु लभ्यते ब्रह्मविद्याफलं तु केवलं ज्ञानादेव तदोच्यते विद्वान् लिङ्गवर्जितः तस्मादलिङ्गः धर्मज्ञः अव्यक्तलिङ्गः अव्यक्ताचारः अथ परिभ्राट् विवर्णवासाः मुण्डः अपरिग्रहः सशिखावान् केशान् निकृत्य विसृज्य यज्ञोपवीतम् इत्यादि श्रुतयः परमहंसपरिव्राज्य प्रतिपादकश्रुतयः अत्र तस्माद् अलिङ्गः लिङ्गवर्जितः लिङ्ग नाम शिखादिरहितः इत्यर्थः लिङ्गवर्जितः विद्वान् नाम लिङ्गवर्जितः तस्माद् अलिङ्गः धर्मज्ञः अव्यक्तलिङ्गः नाम किञ्चित् लिङ्गम् अपेक्षते अयं सन्न्यासी इति मम अस्माकं ज्ञानम् अपेक्षते खलु अव्यक्ताचारः अथ परिव्राट् विवर्णवासाः इत्यनेन एकं वर्णं नास्ति कषायवस्त्रं नाम सर्वान् वर्णान् मिलित्वा खलु कषायवर्णः उत्पद्यते कृत्वा विवर्णवासाः सः विवर्णवासः मुण्डः अपरिग्रहः कस्मादपि परिग्रहः न कर्तव्यः सशिखान् केशान् निकृत्य विसृज्य यज्ञो निकृत्य तत्र केशादिकं त्यक्तव्यं यज्ञोपवीतादिकं त्यक्तव्यम् इति परिग्रहः इत्यस्य अर्थः परिग्रहो न कर्तव्यः इतरस्मान् न ग्राह्यम् भवान् अहं भवतां कृते 5,000 दास्यामि इत्युक्ते केवलं भोजनार्थं भिक्षाचर्यं कर्तव्यम् भिक्षाचर्यं चरन्ति एवं जातं वा अत्र इति ननु भिक्षाचर्यं चरन्ति इति वर्तमानापदेशात् अर्थवादोऽयं न विधायकः प्रत्ययः कश्चित् श्रूयते लिङ् लोट् तव्यानाम् अन्यतमोऽपि तस्मात् वादमात्रेण श्रुतिविहितानां यज्ञोपवीतादीनां साधनानां न शक्यते परित्यागः कारयितुम् भवन्तः शङ्कराचार्याः सन्न्यासिनः इति कृत्वा स्वकीयं पक्षम् उपस्थापयितुम् एवं व्याख्यानं कुर्वन्ति परन्तु अत्र युद्धाय अथ भिक्षाचर्यं चरन्ति इति श्रुतिवाक्ये चरन्ति इति वर्तमान लट्लकारो वर्तते लट्लकारे विधिवाक्यं नास्ति विधिः खलु अपेक्षते अत्र अतः अयम् अर्थवादं स्वीकृत्य कुतः विधायकप्रत्ययः कश्चित् कः भवेत् लिङ् तव्ययादीनाम् अन्यतमेन प्रत्ययेन भाव्यम् त्रिषु लिङ् तव्ययादिषु अन्यतमेन प्रत्ययेन भाव्यम् तेषु त्रिषु एकोऽपि प्रत्ययो नास्ति इति कृत्वा किं भवति एकोऽपि प्रत्ययो नास्ति इति कृत्वा अत्र विधिरिति वक्तुं विधिरिति स्वीकर्तुं न शक्यते अतः किं भवति अयम् अर्थवादो भवति अर्थवादं स्वीकृत्य भवद्भिः यज्ञोपवीतादिधारणं कर्तव्यमिति विधिर्वर्तते पूर्वकाण्डे यज्ञोपवीतादिधारणादिषु विधिर्वर्तते सा विधिः भवद्भिः कथं वारयितुं शक्यते विधिस्तु वारयितुं न शक्यते खलु इति पृष्टे समीचीनं समाधानं वदन्ति भाष्यकाराः तस्मात् अर्थमात्रेण श्रुतिस्मृतिविहितानां केवलम् अर्थवादः तत्रैव न श्रुति स्मृति श्रुतौ स्मृतौ सर्वत्र वर्तते यज्ञोपवीतादिकं कर्तव्यम् इति कर्म कर्तव्यमेव इति वर्तते तदेव वदन्ति साधनानां परित्यागः
अर्थवादमात्रेण श्रुतिस्मृतिविहितानां यज्ञोपवीतादीनां साधनानां न शक्यते परित्यागः कारयितुं यज्ञोपवीत्येवाधीतयाचयेतवा पारिभ्राज्ये ताम् किं वाक्यं पठन्तु तावदध्ययनं विहितम् पारिभ्राज्ये तावत् अध्ययनं विहितम् वेदसंन्यसनात् शूद्रः तस्मात् वेदं न संन्यसेत् इति च पश्य यज्ञोपवीत्येवाधीयेत याजयेद्यजेत वा इति श्रुतिः यज्ञोपवीतं यस्य वर्तते सः यज्ञोपवीति यज्ञोपवीति एव अधीयीत अथवा यजेत् याजयेत् यजेत वा यज्ञोपवीतं यस्य वर्तते सः एव पठेत् पाठयेत् अध्ययनं कुर्यात् अध्यापनं कुर्यात् यजेत् याजयेत् भवतु अस्य एवं मास्तु तर्हि सन्यासिनः यागो नास्ति यजनं नास्ति याजनं नास्ति अध्ययनं नास्ति अध्यापनं नास्ति इति स्वीक्रियताम् तथा वक्तुं न शक्यते कुतः पारिभ्राज्ये तावदध्ययनं विहितं सन्यासाश्रमेपि अध्ययनं कर्तव्यम् इत्युक्तम् सन्यासाश्रमे अध्ययनं चेत् यज्ञोपवीतादिकं भवेदेव इत्यर्थः सन्यासाश्रमः न निराक्रियते सन्यासाश्रमे यज्ञोपवीतादिकं नास्ति इत्यदुच्यते तन्न वक्तुं शक्यते कुतः सन्यासाश्रमेपि यज्ञोपवीतादि अध्ययनं विहितम् अध्ययनं तु यज्ञोपवीतवतः एव इत्युक्त्वा परमहंस परिव्राजकाश्रमः इति कश्चन आश्रमः इति यद् भवद्भिरुक्तं तन्न समीचीनम् किञ्च वेदसंन्यसनात् शूद्रस्तस्मात् वेदं न संन्यसेत् वेदस्य संन्यासं करोति चेत् सः शूद्र एव इति कृत्वा वेदसंन्यसनात् शूद्रस्तस्मात् वेदं न संन्यसेत् इति स्वाध्याय एव उत्सृज्यमानो वाचमिति च आपस्तम्भः उत्सृज्यमानो वाचमिति वापस्तम्भः ब्रह्मोज्झं ब्रह्मनिन्दा च पौरसाक्ष्यं महत् सुहृत् गर्हितान्नात्ययो जग्भिः दुरापानसमानिषट् इति वेदपरित्यागे दोषश्रवणात् ब्रह्मोज्झं ब्रह्मो उत्सृज्यमानो वाचम् इति ब्रह्मोज्झं नाम वेदपरित्यागः ब्रह्मणि वेदनिन्दा कौटसाक्ष्यम् अबद्धसाक्ष्यम् उच्यते खलु कौटसाक्ष्यम् सुहृद्वधः गर्हितान्नाद्ययोः जग्भिः निन्दितं होटेल् मध्ये गत्वा भक्षणं यदस्ति गर्हितान्नाद्ययोर्जग्भिः सुरापानसमानि च इति षड् इति वेदपरित्यागे दोषणश्रवणात् उपासने गुरूणां वृद्धानाम् अतिथीनां उपासने गुरूणां वृद्धानाम् अतिथीनां होमे जप्यकर्मणि भोजने आचमने स्वाध्याये च यज्ञोपवीतिः स्यादिति पारिव्राज्यकधर्मेषु च गुरूपासन स्वाध्याय भोजन आचमनादीनां कर्मणां श्रुतिस्मृतिषु कर्तव्यतया चोदितत्वात् गुरुवाद्युपासनाङ्गत्वेन यज्ञोपवीतस्य विहितत्वात् तत्परित्यागो नैव अवगन्तुं शक्यते यानि इमानि कर्माणि युक्तानि सन्यासिनापि कर्तव्यानि तानि यज्ञोपवीतं विना न कर्तव्यानि परन्तु तद् यज्ञोपवीतं विना कर्तुं न शक्यते इति कृत्वा सन्यासिनः यज्ञोपवीतं नास्ति इति भवन्तः कथं व्याख्यानं कुर्वन्ति इति प्रश्ने समाधानमुक्तम् यद्यप्येषणाभ्यो व्युत्थानं विधीयते एव तथापि पुत्राद् यद्यप्येषणाभ्यो व्युत्थानं विधीयते एव तथापि पुत्राद्येषणाभ्यः तिसृभ्यः एव व्युत्थानं तत् सर्वस्मात् कर्मणः कर्मसाधनाच्च व्युत्थानं सर्वपरित्यागे च अश्रुतं कृतं स्यात् श्रुतं च यज्ञोपवीतादि च आपितं स्यात् च महान् अपराधो विहितकर्मप्रतिषिद्धाचरणनिमित्तः कृतः स्यात् तस्मात् यज्ञोपवीतादि लिङ्गपरित्यागः अन्धपरम्परैव इति पूर्वपक्षः भवन्तः श्रुत्या यादृशः अर्थः प्रतिपाद्यते तम् अर्थं न स्वीकुर्वन्ति अनर्थं च कल्पयन्ति इति कृत्वा भवन्तः श्रुतेः अर्थम् अन्यथायन्ति इति पृष्टे न
विज्ञापवीतं वेदांश्च सर्वं तद्वर्जयेद्यतिः यतिः इति श्रुतेः अपि च आत्मज्ञानपरत्वात् सर्वस्याः उपनिषदः आत्मा द्रष्टव्यः श्रोतव्यो मन्तव्यः इति हि प्रस्तुतम् स च आत्मैव साक्षात् परोक्षात् सर्वान्तरः शनायादि सर्ववर्जितः इत्येवं विज्ञेयम् इति तावत् प्रसिद्धम् सर्वाहीयम् उपनिषदे परम् उपनिषद् एवं परम्परा इति विध्यन्तरशेषत्वं तावन्नास्ति अतो नार्थवादः इदं भवद्भिः अर्थवादत्वम् इति एकः दोषः आपादितः अस्य अर्थवादत्वं नास्ति इति मया तत्त्वसमन्वयात् इत्यस्मिन् सूत्रव्याख्यानावसरे भाष्यकारैः सुस्पष्टं प्रतिपादितम् इति कृत्वा अर्थवादानां वेदान्तानाम् अर्थवादपरत्वं नास्ति इति तावत् अहं नाङ्गीकरोमि केवलं विधिवाक्यमेव प्रमाणम् इति कोऽपि निर्बन्धो नास्ति श्रुतिवाक्यमपि विद्धपरवाक्यमपि प्रमाणं भवति इति चतुस्सूत्र्यां महता प्रयत्नेन भाष्यकारैः व्यवस्थापितं तन्मनसि ध्याय भाष्यकाराः वदन्ति यज्ञोपवीतं वेदांश्च सर्वं तद्वर्जयेत् यज्ञोपवीतं न वेदानपि त्यक्तुं शक्यते वेदाः अपि त्यक्तुं शक्यन्ते इति श्रुतिः कुतः उपनिषदः सर्वस्याः अपि उपनिषदः आत्मज्ञानपरत्वं द्रष्टव्यः श्रोतव्यो मन्तव्यः इति हि प्रस्तुतम् स च आत्मा कीदृशः साक्षात् परोक्षात् सर्वान्तरः अशनायादि सर्वसंसारधर्मवर्जितः इत्येवं विज्ञेयः इति तावत् प्रक्रान्तम् यावत् प्रसिद्धम् सर्वाहीयम् उपनिषद् एवं परम्परा इति विध्यन्तरशेषत्वं तावन्नास्ति अतो नार्थवादः अर्थवादत्वं वक्तुं कस्यचित् विधेः अस्य अङ्गत्वशेषत्वं वक्तव्यं तादृशविधिर्नोपलभ्यते भोः आत्मज्ञानस्य कर्तव्यत्वात् आत्मा च अशनायादि धर्मवान् न भवति इति साधनफलविलक्षणो ज्ञातव्यः अतो व्यतिरेकेण आत्मनः ज्ञानम् अविद्या अन्योऽहमस्मीति न स वेद मृत्योस्तमृत्युमाप्नोति य इह नानेव पश्यति एकथैवानुद्रष्टव्यम् एकमेवाद्वितीयं तत्त्वमस्यात्य श्रुतिभ्यः क्रियाबल साधनं च अशनायादि सर्वसंसारधर्मातीतौ आत्मनः अन्यत् अविद्या विषयम् यत्र हि द्वैतमेव भवति अतः अन्योऽहमस्मीति न स वेद अथ ये अन्यथा अतः विदुः इत्यादि वाक्यशेषेभ्यः एकस्य वाक्यस्य निर्णयार्थं पूर्वतन अग्निमतलग्रन्थराशिरपि द्रष्टव्यः तद्दर्शनेन तात्पर्यमिति किमिदवगम्यते केवलम् एकं वाक्ये यस्मिन् वाक्ये विचारः क्रियते तन्मात्रे विचारः न कर्तव्यः इति अत्र विचारस्य प्रस्तुतिः तत्र स्थापयामः अस्तु महोदय ॐ शान्ति शान्ति शान्तिः हरिः ॐ तत्सत् श्रीरामकृष्णार्पणमस्तु स्थापकाय च धर्मस्य सर्वधर्मस्वरूपिणे अवतारवरिष्ठाय रामकृष्णाय ते नमः रामकृष्णाय ते नमः।